ॐ नमो भगवते वासुदेवाय। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतश्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि। धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमभेदकृत्यं द्वैपायनो विरककादर आजुगाव पुत्रेति तन्मयतयोतरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपम् अतिथितीर्षदां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूधर्महर्भिर्य इमा पुरो विभुर्निर्माय सेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिश्च भगवान् भजांसिहे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अध अष्टमोऽध्यायः। राज उवाच यया गुप्तसहस्राक्षः सभाकान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवत्सन्महकामाख्याहि वर्म नारायणात्मकं यदा तदा यिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृदः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माक तदिहैकमनाशृणु। विश्वरूप उवाच दौताङ्कृपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां व्याघ्यदत्शुचिः नारायणमयं वर्म सन्न्यक्ये तद्भय आगते पादयोर्जानुरोर्वोरु उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादो अकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्यम् अधाभिवा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गल्यष्टपर्वसु न्यस्येदृदय ओङ्कारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्भ्रुवार्मध्ये नकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् अकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्दं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युधं विद्या तेजस्तपोर्मूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रि पद्मपदगेन्द्रपृष्ठे दरारि चर्मासि गदेषु चाप पाशान्तदानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वडुवामनोऽव्यात् त्रिविक्रमख्येवतु विश्वरूपक दुर्गेश्वरभयाजिमुखादिषु प्रभुः पायान्नृंहो सुरयूथपारिः विमुञ्जतो यस्य महाट्टहासं दिशो विनेर्दुर्न्यपदङ्गशर्वाकां रक्षत्वसौ ध्वनियज्ञकल्पः स्वदंष्ट्रयोनीतदरो वराकः रामोद्रिकूडेष्वदभिप्रवासे स लक्ष्मणो व्याद्भरदाग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादा नारायण पादु नरश्चकासात् दत्तस्त्वयोगा ददयोगनादः पायाद्गुणेश कपिलः कर्मबन्धनात् सनल्कुमारो वधुकामदेवा दयः शीर्षा मां पदिदेव हेळनात् देवर्षवर्य पुरुषार्चनान्तरात्
कुर्मा हरिं मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाब्दयादृशभो निर्जितात्मा यञ्जस् यज्ञश्च लोगादबदाञ्जनान्दात् बलो गणाल् क्रोधवशादहीन्द्रकं द्वैपायनो भगवानप्रबोधात् बुद्धस्तूपाखण्डगणात् प्रमादात् कल्किकाले कालमलात् प्रपातु धर्मावनो योरु कृदावतारक मां केशवो गदया प्रादरव्यात् गोविन्द आसङ्गवमात वेणुः नारायण प्राज्ञ उदात्त शक्तिर्मध्यन्दिनिन्दि दिने विष्णुररीन्द्रपाणिः देवोपराग्ने मधुवोग्रधन्वा सायं त्रिधामा वधुमेधवो मां दोषे ऋषिकेश उदार्तरात्रे निशीद एको वद पद्मनाभग श्रीवत्सदामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलदिन्मनेमि भ्रमत्समन्दात् भगवत्प्रयुक्तं दन्दग्धिदग्धग्ध्यरिसैनमाशु कक्षं यदा वादसगो हुदाशक गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिण्डि पिण्ड्यज्जितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयो वारिन् त्वं यादुदानप्रमदप्रेतमातृपिशाच विप्रग्रहघोरदृष्टीन् धरेन्द्रवृद्रविद्रावय कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन् त्वं तिक्मदारा शिववरारी सैन्य ईश प्रयुक्तो मम चिन्ति चिन्ति चंशूषि चर्मन् शतचन्द्रचादय द्विषामखोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयप्रदीपकाका गरुडो भगवान् स्तोत्र तोबच्छन्दोमय प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनस्वनामभिः सर्वपद्मो हरेर्नाम रूपायानायुधानि नः बुद्धीन्द्रयमनप्राणान् पान्दुपार्षदभूषणाः यदा हि भगवानेव वस्तु सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यदैक्यात्मानुभावानां विकल्परहितस्वयं भूषणायुधलिङ्गाख्या दत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्न सदा सर्वत्र सर्वगः विदिक्षु शिक्षूर्ध्वमदः समन्दा अन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मखं वन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यस्यञ्जसाद्येन दंशितो सूरयूथवान् एतधारयमाणस्तु यं यं पश्यन्ति चक्षुषा पदावा संस्पृशेत् सस्य साध्वस्साल्स विमुच्यते न कुतस्ति भयं तस्य विद्यां धारयदो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ सम्मरुधन्वनि तस्योपरि विमानेन गन्धर्वपदिरेकदा ययौ चित्ररथस्त्रीभिर्वृदो यत्र द्विजक्षयः गगनान्यपदस्तस्यः स विमानो ह्यवाक्षिराः स बालखिल्यवजनादस्ति न्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धामस्वमग्न्वगात् श्रीशुक उवाच इदं शृणुयात् काले यो धारयति च धृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एदां विद्यामधिगतो विश्वरूपा च तक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृदे सुरान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नाम अष्टमोऽध्यायः। श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।